अस्मिन् लोके यथा न्याय परिपालना सिद्ध्यर्थम् अस्मिन् देशे क्षामणांबर महामारी प्रवेशाग्नि भयकार चौराद सकल भय निवारणार्थम् आगमिष्यमान द्विसहस्राधिक एकोनत्रिंशत्वत्सरे शीघ्रकाल राष्ट्र मुख्यमंत्री पदवी योग्यता सिद्ध्यर्थं देश परिपालना सिद्ध्यर्थं अस्य राष्ट्रस्य प्रजाहितानां सुपरिपालना सिद्ध्यर्थम् अस्मिन् प्रतिष्ठा महोत्सवाङ्गत्वेन गणपति पूजाख्यं कर्म करिष्ये। ओम आरोढिर्विघ्नोत्तर कर्मकारित्यर्थो श्री महागणाधिपति पूजां करिष्ये। ओम गणानि तंग कलशाराधनं करिष्ये। पूर्ण कलशमादाय कलशे सुधावत पवित्रे परिशिच्यते। यज्ञे वर्धते कृष्णे गोदावरी सरस्वती इंद्रावे योजलेऽस्मिन् सन्निधिं कुरु। गणाधिपतये नमः। पूजार्थं दुर्रक्षयकारकाशोदकेन पूजा द्रव्याणि संप्रोक्ष आत्मानं च संप्रोक्ष्य गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिस्सेदसादनो श्रीमन्महागणाधिपतिं नमः। ध्यायामि ध्यायामि नवरत्नगजल सिंहासनं समर्पयामि। पाद्यं समर्पयामि अर्घ्यं समर्पयामि। आत्मीयं समर्पयामि सिद्धोदकस्नानं समर्पयामि। अनन्तरं शुद्धाचमनीयं समर्पयामि वस्त्रार्पं समर्पयामि। वेदार्थमक्षदान् समर्पयामि धत्वारान्दराधर्षा नित्यपुष्टाङ्गरेषणे ईश्वरेण सर्वभूतानान्तामिहोपक्वये श्रियं दिव्यश्री चन्दनं समर्पयामि। आयने देवरायणे दुर्वारोहन्तु पुष्पिणीः परदाश्च मुण्डरे एकानि समुद्रस्य गृहायिमे समर्पयामि। पुष्पे पूजयामि। ॐ सुमुखाय नमः ॐ एकदन्ताय नमः। ॐ कपिलाय नमः ॐ गजकर्णिकाय नमः। ॐ लम्बोदराय नमः ॐ विकटाय नमः। ॐ विघ्नराजाय नमः ॐ विनायकाय नमः। ॐ धूमकेतवे नमः ॐ गणाध्यक्षाय नमः। ॐ भालचन्द्राय नमः ॐ गजाननाय नमः। ॐ वक्रतुण्डाय नमः ॐ सर्पकर्णाय नमः। ॐ हेरम्बाय नमः ॐ स्कन्दपूर्वजाय नमः। ॐ सर्वसिद्धिप्रदायकाय नमः महागणाधिपतये नमः। पूजां समर्पयामि। धूपं सार्गिच्छामि सार्जुबिस्तार ओम वनस्पत्यच्छवे दिव्यैर्नानागन्धैः सुरैरः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। महागणाधिपतये नमः। धूपमाग्रापयामि। दीपं दर्शयामि। अन्ते सिद्धाचमनीं समर्पयामि। नैवेद्यं प्रोक्ष्य परिशिच्य अमृतं भवतु। महागणाधिपतये नमः। नारिकेल शुक्लान् निवेदयामि। ॐ ॐ ॐ ॐ मध्ये मध्ये पाणिं समर्पयामि। हस्ते प्रक्षालयामि। प्रक्षालयामि सिद्धाचमनीं समर्पयामि। ताम्बूलं समर्पयामि। భజంతులు గట్టమేను ఓం బలవంతం ప్రభుత్వమేవ पार्वतीपदे हर हर महादेव हर बोलो गणेश महाराज की। आघाभ्यार्थं भोजनाय सुरैरवे विघ्नजितेष्टस्मै गणाधिपतये नमः। नमः। पारयोः वर्णदिव्यमन्त्रपुष्पं समर्पयामि। आत्मप्रदक्षिणं समर्पयामि। सर्वात्मकः सर्वन्द्रियेन्द्रो श्रीमहागणाधिपति सुप्रीतः सुप्रसन्नावरदो भूत्वा विघ्नमस्तु भवन्तो महान्तोऽनुगृह्णन्तु उत्तरेणुपकर्मण्यविघ्नमस्तु। अधिपतिप्रसादो शिरसा गृह्णामि। सहस्रपरमादेवी शतमूला शताङ्कुरा हरतु मे भावन्दोर्वादुस्वप्ननाशनि। शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। सर्पेभ्यो येकेन पृथिवीमनो अन्तरिक्षे ये द्वितेभ्यः सर्पेभ्यो नमः। सूत्रादिदेवताय नमः। सर्वोपचारपूजां समर्पयामि। ओम
విశ్వేత్తారే రవనేడు ప్రవాచ్యాయ జగర్థమగవన్నింద్రసన్వదే ఆరావతయ్యత్పురుషం హృదం స్వభావృణోశ్వరభాయ ఋషి బంధవే దయచేసి ఇప్పుడు జగన్మోహన్ రెడ్డి గారు యజ్ఞం చేసే ప్రాంతంలోకి వెళ్తారు. ఓన్లీ కంకణం కట్టుకున్న వాళ్ళు మాత్రమే లోపలికి వెళ్ళాలి కాబట్టి ఎవరు ఇక్కడికి రావద్దని మనవి. ఓన్లీ కంకణదారులు మాత్రమే ఇక్కడికి రావాలి. ఓన్లీ కంకణదారులు మాత్రమే రావాలి. ఓన్లీ కంకణదారులు మాత్రమే రావాలి. ఓకే. ఓన్లీ కంకణదారులు మాత్రమే రావాలి. వాడేడు బద్రి పూర్ణావతి ఎవరు రాకూడదు. అదొకటే వేయించండి. 3 స్వాహాకరాలు వేసి పూర్ణావతి వేయించండి చాలు. ఆయన ఉన్నాడు కదా కూర్చోండి కూర్చోండి